इदं नियमद्वयं व्याकरणेन वक्तव्यं तच्च श्रुतिमूलकं तदेव तत्र हेतुः प्रामाण्यम् उक्तं श्रुतिमूलकत्वात् व्याकरणेन यत् क्रियमाणम् अस्ति तत् श्रुतिमूलं न भवितुमर्हति। श्रुतिमूलकत्वाभावः तत्र दोषः। तत्र प्रथमः हेतुः दत्तः अस्य श्रुतिः मूलतया न विद्यते एतदर्थः विधायिका श्रुतिर्नास्ति इत्यतः श्रुतिमूलकत्वाभावात् प्रामाण्यं न भवति इति। तत्र प्रथमस्तावत् नियमः साधुनिव प्रयुञ्जीत नासाधुनिति प्रयोगनियमः। एतादृशार्थः विधायिका श्रुतिस्तावत् नोपलभ्यते। अथवा यदि चिन्तयामः अनेन नियमेन तथापि नियमेन किञ्चित् विशेषः वक्तव्यः। इदानीं शब्दस्य तावत् प्रयोजनं लोके दृष्टं प्रयोजनं प्रत्ययः व्यवहारस्य। इदानीं शब्दस्य तत्र साधुशब्दात् यः प्रत्ययः जायते यश्च व्यवहारः साधुशब्दद्वारा भवति स एव प्रत्ययः इत्युक्ते ज्ञानं। व्यवहारः इति शब्दप्रयोगः, प्रत्ययः इत्युक्ते तस्मात् अर्थज्ञानम् इति। एवं साधुशब्देभ्यः यथा व्यवहारः यश्च प्रत्ययः अवगम्यते स तत् समानमेव व्यवहारः गावि इत्यादिभ्यः असाधुशब्देभ्योऽपि जायते इत्यतः इदानीं साधुनेव प्रयुञ्जीत नासाधुनिति साधुप्रयोगे नियमः यः क्रियमाणः अस्ति तेन नियमेन प्रयोगे व्यवहारे वा किञ्चित् नूतनं नैव उत्पाद्यते, विशेषः नैव उच्यते इत्यतः नियमस्य इयं सम्भावना नास्ति, प्रयोगनियमस्य सम्भावना नास्ति इत्युक्तम्। इदानीम् उच्यते भवतु नाम साक्षात् दृष्टार्थकतया अस्य किञ्चित् प्रयोजनं नोपलभ्येत तथापि यथा व्रीहिन् अवहन्ति इत्यादौ अवहननेन व्रीह्यपूर्वं भावयति इत्यादिना यथा अदृष्टार्थकत्वम् अस्माभिः कल्प्यते तद्वत् प्रकृतेपि साधुनेव प्रयुञ्जीत नासाधुनि इत्याकारकः प्रयोगनियमः तेन प्रयोगनियमेन अदृष्टार्थकत्वं किञ्चित् वक्तव्यम् इति चेत् तथा वक्तुं न शक्यते। व्रीहीन् अवहन्ति इत्यादिषु स्थलेषु साक्षात् अवहननबोधिका श्रुतिः उपलभ्यते व्रीहीन् अवहन्ति इत्याकारिका। प्रकृते तु साधुशब्दप्रयोगार्थिका काचित् श्रुतिरेव न उपलभ्यते चेत् साधुशब्दः प्रयोक्तव्यः इति विहितत्वाभावात् तस्य पुनः नियमत्वम् अनेन अदृष्टार्थकत्वं स्वीकर्तुं न शक्यते इति दृष्टान्तदाष्टान्तिकयोः वैषम्यात् व्रीहिस्थले एव प्रकृते अदृष्टार्थकत्वं कल्पयितुं न शक्यते। व्याकरणेन साधुनेव प्रयुञ्जीत इति नियमः इति उच्यते चेत् इदानीं भूषणसारे नानृतं वदेत् इति कश्चन विधिः प्राप्तः। विधिः श्रुत्युक्तः विधिः सः। तर्हि अयं नियमः व्याकरणेन उक्तः न, यतोहि व्याकरणेन उक्तः नास्ति, परन्तु व्याकरणम् अमुं विषयं समर्थयत्। एवम् अग्रे सिद्धान्तरक्षे तत् आगमिष्यति। प्रयोगनियमः श्रुत्या उच्यते तत्र साधूनेव प्रयुञ्जते इति प्रयोगनियमः। तत्र घटकीभूतः साधुपदार्थः कः इति विचारसन्दर्भे साधुत्वं च व्याकरणादि शास्त्रफलादेव अवगन्तव्यम् इति तत्र व्याकरणस्य उपयोगिता अस्ति। अग्रे सिद्धान्ते एकः नियमः श्रुत्युक्तः श्रुतिमूलकः, अपरः नियमः व्याकरणमूलकः इति शास्त्रपरम्परामूलकः इति। इदानीं तावत् अतः प्रयोगनियमः एतावता निषिध्यते। तर्हि साधुस्वरूपनियमो भवेत् इति चेत् तत्रापि श्रुतिमूलकत्वं तत्रापि वक्तव्यम्। इदानीं शब्दास्तावत् अनन्ताः सन्ति। पूर्वपक्षी वदति व्याकरणेन प्रयोगनियमः क्रियते किञ्चित् आधारीकृत्य सः वदति इति वक्तव्यम्। आधारम् आश्रयते सः आधारः न लभ्यते इति अस्माभिः इदानीं व्याकरणस्यैव प्रामाण्यं वक्तव्यं। तर्हि एतादृशः नियमो वक्तव्यः इति अस्माभिस्तु प्रामाण्यं स्वतन्त्रतया नैव उच्यते, श्रुतिमूलकतया एव प्रामाण्यं वक्तव्यं। व्याकरणेन तु नाम भवेत् कदाचित् किञ्चित् वाक्यम् उपलभ्यते, श्रुतौ तादृशार्थः विधायिका श्रुतिरेव उपलभ्यते इति श्रुतिमूलकतावत् प्रामाण्यं वक्तव्यम्। अतएव मूलं नैव उपलभ्यते इति पूर्वपक्षस्य आशयः। व्याकरणस्य स्वतन्त्रतया प्रामाण्यं तु निषिद्धमेव। कस्याश्चिदपि स्मृतेः स्वातन्त्र्येण प्रामाण्यं दृष्टं नास्ति। अतः इदानीं साधुस्वरूपनियमस्तावत् उच्यते। इदानीं साधुस्वरूपनियमः वक्तव्यश्चेदपि तदानीं मूलं किञ्चित् वक्तव्यम्, अनुसन्धातव्यं। तत्र प्रतिशब्दम् उच्चार्य अयं शब्दः साधुः अयं शब्दः असाधुः इति वक्तव्यं। तादृशार्थः विधायिकश्रुतिस्तु कदाचित् नोपलभ्यते एव, अथवा तादृशश्रुतेः कदाचित् सम्भावना एव नास्ति।
शब्दास्तावत् अनन्ताः सन्ति अनन्तेष्वपि शब्देषु एकस्यैव शब्दस्य अनेके अपप्रष्टाः शब्दाः उपलभ्यन्ते प्रतिशब्दम् उद्दिश्य अयं शब्दः साधुः अयं शब्दः असाधुरित्यर्थः विधायकश्रुतिरेव अवैधुं न शक्यते इति महद्गौरवं तादृशी सम्भावना एव नास्ति इत्यतः स्वरूपनियमबोधिकापि श्रुतिः नोपलभ्यते इत्यतः साधुस्वरूपं बोधयतः व्याकरणस्यापि अप्रामाण्यम् इति एतावता आयाति यथावता प्रयोगनियमः अथ च स्वरूपनियमः उभयथापि न सम्भवति इत्यतः इदं व्याकरणम् अप्रमाणम् इति पूर्वपक्षस्य आशयः अस्ति तत्र इतोपि एवं वक्तव्यं तर्हि श्रुतीनां सम्भावना तु नास्ति प्रतिशब्दम् उद्दिश्य तत्तत् शब्दस्य साधुत्वं तत्तत् शब्दस्य असाधुत्वं निर्वक्तुं किञ्चित् काचित् श्रुतिः नोपलभ्यते श्रुतिर्मास्तु एवं कुर्मः साधुत्वस्य किञ्चित् निर्वचनं भवेत् इदं नाम साधुत्वम् इदं नाम असाधुत्वम् इति तद्द्वारेणैव साधुत्वविवेको भवेत् इति चेत् तादृशं साधुत्वलक्षणं सर्वत्र अनुगतं किञ्चित् वक्तुं न शक्यते यदि तावदुच्येत साधुत्वं नाम अर्थप्रत्यायकत्वम् अनादित्वस्य वाचकत्वं वा साधुत्वम् इति लक्षणम् उच्यते चेत् तत् साधुत्वं तु अपभ्रष्टेष्वपि शब्देषु अस्ति अर्थप्रत्यायकत्वमपि अस्ति वा अनादित्वस्य वाचकत्वमपि अस्ति इति तादृश साधुत्वलक्षणस्य अपभ्रष्टेष्वपि सत्त्वात् अनुगतं किञ्चित् लक्षणं निर्वक्तुं न शक्यते अनादित्वम् अपभ्रष्टशब्दे अनादित्वम् अनादित्वम् अस्ति खलु यथा शब्दाः साधवः सन्ति तद्वत् असाधवः शब्दाः सन्ति अपभ्रष्टः संसारस्य अनादित्वम् अस्ति खलु शब्दः उत्पद्यते जनिः शब्दाः उच्चार्यन्ते अनादित्वं चेत् अपभ्रष्टत्वं न स्यात् कथं विरुद्धमस्ति वा अनादित्वम् अपभ्रष्टत्वम् इति विरुद्धमेव कथं अपभ्रष्टत्वं नाम क्वचित् शुद्धमासीत् तस्य अपभ्रंशो जातः शब्दोऽपि कदाचित् अविकारः शब्दोऽपि उत्पद्यते खलु शब्दोऽपि उत्पद्यते यथा संसारस्य अनादित्वं तद्वत् आदिर्नोपलभ्यते इत्येव अनादित्वम् कस्य तदेव उच्यते तदेव दूषणमुच्यते अनुगतं किञ्चित् लक्षणं नोपलभ्यते अत एव साधुत्वं निर्वक्तुं न शक्यते अपभ्रष्टानाम् अनादित्वं गतम् इत्येव असाधुरेव भ्रष्ट अनुक्त्वा केवलम् असाधुः वदामश्चेत् साधु विवेक तदेव अनुपभ्रष्टत्वमेव असाधुत्वमिति वक्तव्यम् इदानीं शब्दः एकः अस्ति तस्मात् किञ्चित् कण्ठतालुवादि अभिघातेन शब्दः निष्पद्यते तत्र काचित् त्रुटिरावत् चेत् शब्दः किञ्चित् भिन्नतया उच्चार्येत स एव अपभ्रंश इत्युच्यते अतः अपभ्रष्टः इति चेसुरा इति कुर्वन्तः परागौ इत्यादौ साधुशब्दस्यैव कर्णादिदोष माध्यमेन उच्चारणे अपभ्रष्टत्वम् इति उच्यते अयं तु अपभ्रंशः सर्वदापि सम्भवति इत्यतः अस्यापि अनादित्वम् एव उच्यते एते ये दत्तम् अपभ्रंशशब्दस्य एवं असाधुशब्दस्य कश्चन भेदः प्रतीयते यथा घटस्य पट इति आङ्ग्लभाषायां संज्ञा अस्ति सा संज्ञा अपभ्रंश इति वक्तुं न शक्यते परन्तु घड़ा इति तु अपभ्रंशितः अस्ति परन्तु पट इति यद् अस्ति आङ्ग्लभाषायां घटपट इति असाधुः घड़ा इति अस्ति अपभ्रंश घटपटात् पटः आगच्छति वक्तुं न शक्यते अपभ्रंशो नाम विकारः स च विकारः कीदृशः इति निर्वक्तुं न शक्यते अनिर्वचनीयः विकारः अस्ति बहुभिः प्रकारैः विकारः जायते कदाचित् एकशब्दोऽपि तस्य अत्र पारम्परिकम् आनुकूल्यभेदोऽपि कदाचित् विकारेण भवितुमर्हति श्रुतपरम्परायां किञ्चित् अर्थविकार अन्यस्मिन् अर्थे अन्यशब्दप्रयोगः अयं विकारः साधित्वं तु विकारत्वेन आगच्छति अनादित्वं न सम्भवति शब्दानां न यथा संसारस्य अनादित्वं नाम अपभ्रष्ट इति संज्ञा एव तस्य साधित्वम् आगच्छति अनुत्पाद्यमानत्वम् इति अनादित्वं नास्ति अनुत्पाद्यमानत्वम् इति अनादित्वम् अत्र अविवक्षितमस्ति यथा संसारः अनादित्वम् अपभ्रंशः नाम अपभ्रष्टः शब्द एव शब्दस्तु नित्यः मीमांसकानां मध्ये तर्हि नित्यस्य कथम् अनादीनः भवति अपभ्रष्टः शब्द एव खलु
तस्य अपभ्रंशः ज्ञानम् अनित्यं स्यात् ज्ञानं धन्यं स्यात् शब्दः यथा तत्र वेदान्तिनां मध्ये शब्दाभासः कथं वक्तुं शक्यते कश्चित् प्रसिद्धः अर्थस्तु वक्तव्य एव अनर्थकस्य शब्दस्य साक्षात् लक्षणाय अयम् अर्थः इति वक्तुं शक्यते समानायाम् अर्थावगतौ शब्दैश्च शास्त्रेण धर्मनियमः इति महाभाष्यकारः वदति अतः वाचकत्वं तदेव उपपादयितुम् इष्यते समानायाम् अर्थावगतौ इत्युक्ते अर्थावगतिस्तु समानरीत्या भवति तत्र शक्तिः का अङ्गीकृता अभिधा अङ्गीकृता वा लक्षणाङ्गीकृता वा व्यञ्जनाङ्गीकृता वा इति विचार्यते लक्षणया सः बोधः जातः इति न वक्तुं शक्यते व्यञ्जनया वा बोधः जातः इति न वक्तुं शक्यते शक्तिमूलकत्वात् अभिधामूलकत्वात् लक्षणव्यञ्जनयोः साक्षात् वाचकत्वम् इति तु पूर्वपक्षिणः तदेव आक्षेपति सः वाचकस्यापि वाक्यस्य लक्षणत्वं यथा अङ्गीक्रियते तदेव वाचकस्यापि उपभ्रंशादेः लक्षणत्वम् तत्र वाक्यावयवाः वाचकाः सन्ति अत्र कश्चिदपि साधुशब्देभ्यः असाधुशब्देभ्यश्च समानप्रत्ययः समानस्य व्यवहारः जायते तथापि तत्र सः व्यवहारः कथम् उपपादनीयः इत्युक्ते साधुशब्देभ्यः एव अयम् अर्थस्य प्रतीतिः इयम् अर्थस्य प्रतीतिः वक्तव्या साधुशब्दाय वाचकाः सन्ति इदानीम् असाधुशब्देभ्यः यः अर्थबोधः जायते तत्तु यथा नैयायिकैः तत्र साधुशब्दस्मरणद्वारा अर्थबोधः इत्युच्यते तद्वत् अत्रापि असाधुशब्दैः साधुशब्दोपस्थापनद्वारा अर्थस्य उपस्थितिः क्रियते इति वक्तव्यम् इदानीं साधुशब्दम् अजानतां बोधानां पत्रयति चेत् तत्र शक्तिभ्रमः भवति इति द्वितीयः पक्षः शक्तिभ्रमाद् वा तत्र साधुशब्देभ्यः असाधुशब्देभ्यः अर्थप्रतीतिः इति वक्तव्यम् मत्स्थले उत्तरकालिकः बाधः प्रात्यक्षिकः भवति अथवा अनुभूयते इति तथा शास्त्राभ्यासः अस्ति चेत् अनुभूयेत अन्यथा न अनुभूयेत आजीवनं भ्रमः इति वक्तव्यं यावत् शास्त्राभ्यासः भवति तावत् भ्रमः न भवति एतावता अतः वाचकत्वं साधुशब्दानामेव असाधुशब्दानां तु वाचकत्वं नेष्यते इति पक्षः आयाति तद् गौरवम् अस्ति अतः लाघवात् साधुशब्दस्यैव शक्तिः तेषामेव वाचकत्वम् असाधुशब्दानां तु तत्तत् साधुशब्दोपस्थापनद्वारा अर्थप्रत्ययः इति व्यवस्थितं तर्हि इदानीं तावता गोपदे एव शक्तिः गोपदमेव वाचकं गोणिपदं न वाचकमिति आयाति तर्हि तत्र इदं विनिगमनाविरहः आक्षेपति विरहम् आक्षेपति तत्र गोपदमेव साधु गोणिपदम् असाधु इति कथं तत्र निश्चीयते इति चेत् तत्र विनिगमनाविरहः स्यात् इति जिज्ञासा तत्र उच्यते वस्तुतः अत्र तत्तद् पाणिन्यादिमुनिभिः प्रणीतं यद् व्याकरणं तस्य व्याकरणस्यैव अत्र विनिगमकत्वं वक्तव्यं गोपदम् अस्मिन् अर्थे साधु गोणिपदम् अस्मिन् अर्थे असाधु इत्यत्र तत्र विनिगमनः अस्ति व्याकरण परम्परायां तत्र विनिगमनः अस्ति अतः विनिगमनायाः विरहः नास्ति इत्यतः साधुशब्दानामेव वाचकत्वम् असाधुशब्दानां न वाचकत्वम् इति सिद्ध्यति तथा च अग्रे तर्हि एतावता प्रयोगनियमः वक्तव्यः अग्रे प्रयोगनियमः वक्तव्यः साधुस्वरूपनिर्णयस्य वक्तव्यः तदर्थं श्रुतिः पूर्वम् उक्तमासीत् आक्षिप्तमासीत् श्रुतिः मूलं नास्ति इति आक्षेपः आसीत् तस्य कृते उच्यते वस्तुतः अत्र साधूनेव प्रयुञ्जीत नासाधून् इति एका एव श्रुतिः कल्पनीया पूर्वपक्षे अनन्तश्रुतिकल्पनापत्तिः दोषः आसीत् अत्र उच्यते एका एव श्रुतिः कल्पनीया साधूनेव प्रयुञ्जीत नासाधून् इति अनया श्रुत्या साधुप्रयोगः उच्यते तत्र साधुप्रयोगे किं नाम साधुत्वम् इति जिज्ञासायां तु साधुत्वम् अवश्यमेव निर्वचनीयम् इदानीं किं नाम साधुत्वम् इति जिज्ञासायाम् अत्र ग्रन्थकारेण लक्षणचतुष्टयं प्रदत्तं तत्र प्रथमतः अनादिवाचकत्वं साधुत्वं पुनः अनपपृष्ठत्वं वा पुनः व्याकरणव्यासजनितसंस्कारव्यङ्ग्या जातिः अथवा प्रमितवृत्त्या अर्थप्रतिपादकत्वं साधुत्वम् इति लक्षणचतुष्टयं प्रकारचतुष्टयं प्रमितवृत्त्या अर्थप्रतिपादकत्वं साधुत्वम् इति निरूपयामि इदानीं सामान्यतः अनादिवाचकत्वम् अनपपृष्ठत्वम् इति च मनसति यथा तत्र हुम् इत्यादयः शब्दाः सन्ति अनर्थकाः शब्दाः तेष्वपि अधिव्याप्तिरस्ति इत्यतः तत्र लक्षणान्तरम् उक्तमस्ति व्याकरणभ्यासजनितसंस्कारव्यङ्ग्या जातिः साधुत्वं जातिः इति अनर्थकेषु
तत्र वाचकत्वम् अस्ति अनुपपृष्ठत्वमपि अस्ति अव्याप्ति वा अतिव्याप्ति अतिव्याप्ति तत्र इदं किञ्चित् विचारणीयमस्ति तत्र एकाग्रतया उमादिशब्देषु अनर्थकेषु अतिव्याप्तिः इति विचारितम् साधुत्वस्य अतिव्याप्तिः वाचकत्वं लक्षणं तस्य अनादित्वं गच्छति तत् यत्किञ्चित् अनर्थकेषु अतएव अयम् अंशः विचारणीयः अस्ति टीकाकृतैः अव्याप्ति इति सम्यक् इति भाति निष्ठादीनां तु साधुत्वं वैज्ञानिकस्य प्रयोगः क्रियते एवं अग्रे गत्वा अस्माभिः सिद्धान्ततः प्रमितवृत्ते अर्थप्रतिपादकत्वम् इति लक्षणेन सर्वेषामपि साधुत्वं सम्पादनीयमस्ति तत्र व्याकरणे प्रसिद्धानां टिभु भ टिभु इत्यादि संज्ञानामपि साधुत्वं वक्तव्यमस्ति आधुनिकसङ्केतितानां नाम्नामपि साधुत्वं वक्तव्यमस्ति एतावता इदं प्रतीयते यत् धूम् इत्यादयः ये शब्दाः सन्ति तेषामपि साधुत्वं वक्तव्यम् अधिकरी अनर्थकौ इत्यपि अस्ति अनर्थकयोरेव कामवचनीया संज्ञा भवति तेषां प्रद्योगिव द्वितीया विभक्तिः भवति तत्र अवश्यं साधुत्वम् इष्टमेव अत्र हुंफटादयः शब्दाः व्याकरणेन न निष्पादयितुं शक्याः इति कृत्वा व्याकरणशास्त्रमेव साधुत्वबोधकम् इति निश्चित्य तत्र साधुत्वमेव गच्छति साधुत्वं नास्ति वाचकत्वं लक्षणं गच्छति चेत् अतिव्याप्तिः अत्र लक्षणं तु विभज्य उक्तं तत्र अनादिवाचकत्वम् अनादित्वस्य वाचकत्वम् अनादिवाचकत्वम् एकं पुनः अनपपृष्ठत्वं वा इति अनादिवाचकत्वं कथमस्ति अत्र द्वितीयं लक्षणम् अत्र गच्छति अनपपृष्ठत्वम् इति अनादिवाचकत्वम् इत्यत्र विभज्य लक्षणं नाख्यातं खलु अनादित्वम् इति एकम् अनादित्वे स्थिति वाचकत्वम् इति एकम् इति वाचकत्वमपि तत्र केवलम् अनादित्वं मात्रोक्तौ तत्र दोषः वाचकत्वं तु दोषः नास्ति तृतीयलक्षणे अनुदानं क्रियमाणमस्ति तत्र एवमस्ति तत्र भर्तृहरिणा अनपपृष्ठतानादि तथा विधेययोग्यता व्याक्रियात् व्यञ्जनीया वा जातिस्साधु किमपि विस्मर्यते साधुता इति तत्र एकं निर्वचनम् उक्तं तेषां व्याख्यानप्रसङ्गे भारतस्य किञ्चित् भिन्नं व्याख्यातम् अप्रकाशकारे किञ्चित् भिन्नं व्याख्यातं पार्थसाध्यमिश्रेणापि इदं तस्मादेव लक्षणम् अङ्गीकृतम् अनपपृष्ठता इति तत्र पक्षद्वयम् आगतम् अनपपृष्ठत्वम् अथ च अनादित्वम् एतद्वयं परस्परं विशेषणविशेषणापन्नमस्ति इति एकः पक्षः आगतः परन्तु अन्ततः गत्वा इदं द्वयं परस्परं विशेषणविशेषणापन्नं भवितुम् अर्हति इति कृत्वा अनादित्वं भिन्नं पुनः अनपपृष्ठत्वं भिन्नम् इति लक्षणान्तरं कृतमस्ति तदानीं दोषः तदानीं अनादित्वपक्षे अनादिशब्दाः हुंफटादयः वर्तन्ते इति कृत्वा तेषु दोषाः तद्वारणाय साधुत्वं नाङ्गीकृतं साधुत्वं व्याकरणनिष्पाद्यत्वं साधुत्वम् अस्ति खलु तद् व्याकरणेन न निष्पाद्यते इति कृत्वा साधुत्वं द्वितीयलक्षणे अनादित्वपदं न आवश्यकं वाचकत्वमात्रम् अवगतं साधुत्वात् द्वितीयं लक्षणम् अत्र भिन्नं कृतम् अनपपृष्ठत्वम् इति वदन्ति इत्यादीनां अनादि वसन्ति इत्यादीनां तत्र व्याकरणव्यासजनित तदस्ति तत्र मात्रम् अलं साधुत्वात् अनादित्वं तु अपेक्षितं खलु अनादिशब्दाः श्रुत्युक्ताः अपेक्षिताः सन्ति अत्र साधुशब्दाः भवति हा साधुशब्दः इत्युक्ते आधुनिकसङ्केतेषु साधुत्वम् अस्ति तेषां साधुत्वं अस्ति अस्ति तदेव साधुत्वम् इति रूपः तद् प्रमितवृत्ते अर्थप्रतिपादकत्वम् इत्युच्यते अत एव अनादित्वं नापेक्षितं तत् यावत्पर्यन्तं साधयः अनुगृहीताः न सन्ति अतः तत्र व्याकरणाभ्यास इत्युक्ते साधुशब्दस्य व्यवहारः तत्र जायते इदानीं साध्वतिरिक्तेषु शब्देषु अपि साधुशब्दव्यवहारात् साधुत्वं जातिः इति न वक्तुं शक्यते अतः अन्ततो गत्वा इदं लक्षणं परिस्क्रियते यत् प्रमितवृत्त्या अर्थप्रतिपादकत्वं साधुत्वम् इति तत्र प्रमितवृत्त्या अर्थप्रतिपादकत्वं तत्र प्रमितत्वं नाम प्रमाविषयत्वं तेन शक्तिभ्रमात् यः अपभ्रंशात् शब्दात् अपभ्रष्टशब्दात् जायमानः अर्थबोधः तत्र प्रमायपूर्णं सत्यं प्रविष्टा न प्रमाणं सत्येन प्रविष्टा यथा तावत् प्रमातुं वृत्तिः कीदृशी अपेक्षते इत्युक्ते प्रमिता वृत्तिर्भवेत् अत्र यथा पूर्वमेव भवता उक्तं
यथा तत्र गोडे गोता इत्यादि शब्दानामपि कदाचित् बाधः उत्तरकाले बाधो न दृश्यते न दृश्यते इति न अतः तस्य तस्य दृश्यते न वा इति विचारः तत्र शास्त्रव्यासवतां दृश्यते अन्येषां न दृश्यते इति शास्त्रव्यासः जानाति गोडे शब्दः असाधुः तस्य भ्रमः अस्ति येषां न दृश्यते तेषां कृते परमात्मा तत्र अस्ति न इति अस्त्येव इति वक्तव्यं स भ्रमात्मकः इति वक्तव्यः परमात्मज्ञानं नास्ति भवतां परमात्मा भवन्तः इदानीं ख्यातिवादिनः इत्यादीनामपि प्रतिपाद्यानां जीव इत्यादीनामपि तत्र साधुत्वं वक्तव्यमिति विविधकृत्य अर्थप्रतिपादे कर्तुं साधुत्वं लक्षणं सङ्गच्छति इदानीं एतावता साधुनेव प्रयुज्यते नासाधुः इति श्रुतिः अनुमिता श्रुतिरस्ति तत्र साधुत्वं नाम प्रयुज्यकृत्य अर्थप्रतिपादे कर्तुं साधुत्वम् अत्र पुनः नियामकम् इदं व्याकरणम् इत्यतः व्याकरणस्य प्रामाण्यं सिद्ध्यति एतावता तु अन्विता श्रुतिरिति प्रतिपादितम् अग्रे गत्वा प्रत्यक्षापि श्रुतिः उपलभ्यते यथा ब्राह्मणेन अनापभाषितवै न मिलित्स्यते वै मिलित्स्व अवायषे अपशब्दः इत्यादयः श्रुतयः तत्र उपलभ्यन्ते तासां श्रुतीनाम् इयं वादसनीय शतपथब्राह्मणस्य श्रुतिरस्ति पुनः अनया श्रुत्या बोधिताया निषेधः भाषणनिषेधः स च ज्योतिष्ठोम प्रकरणात् पठितत्वात् नान्यतमवाद इत्यादि प्रकरणे पठितत्वात् ज्योतिष्ठोमम् इति एकः पक्षः यथा भाष्यकारेण भगवतभाष्यकारेण प्रतिपादितम् एकमात्रे अयं नियमः अन्यत्र अनियमः इति कथनेन सर्वत्र ज्योतिष्ठमात्रिके यज्ञेषु अयं नियमः प्रवर्तते इति विषयः अग्रे आगतः तद्रीत्या सामान्यतः यज्ञे साधवः शब्दाः प्रयोक्तव्याः तत्र ऐकाग्रवस्तुं प्रयुज्य सारस्वतीमिष्टिं निगमति इत्यादिकं तत्र प्रायश्चित्तविधानात् कर्तव्यत्वम् अस्य अवगम्यते पुरुषार्थत्वमपि वक्तव्यं तत्र सामान्यतः एकः शब्दः सम्यक् ज्ञातः सुष्ठुः प्रयुक्तः सर्वे लोके च कामो भवति इत्यादि वाक्येन इत्यादि श्रुत्या सामान्यतः साधुशब्दप्रयोगे सत्यपि तस्य फलवत्वं वक्तव्यमिति पुरुषार्थत्वमपि साधुशब्दप्रयोगस्य अस्ति इति प्रतिपाद्यते